श्री गुरुभ्यो नमः। लिंग पुराणोक्त दिशा प्रपंचः ईश्वरे एव वर्तते इति शिवलिंगं ज्ञापयति। अत्र लिंगस्य उपरि विद्यमानः भागः तावत् समग्रं जगत् ब्रह्माण्डस्य द्योतकम्। तस्य अधः विद्यमान आधारशिला एव ईश्वरः। अतः ब्रह्माण्डः तावत् ईश्वरं अधिष्ठाय एव स्थितं वर्तते। ईश्वरः एव समग्रस्य जगतः आधारभूतः इति शिवलिंगं ज्ञापयति। ईश्वरस्य शिरसि विद्यमाना गंगा तावत् शुद्धतायाः द्योतिका भवति। चंद्रकला तावत् शान्तेः क्षमायाश्च चिह्नम्। ललाटे विद्यमानं त्रिनेत्रं तावत् क्रोधः। अतः तत् सर्वदा पिहितमेव भवेत्। कंठे विद्यमानः सर्पः तावत् भयाभावस्य सूचकं, नाम भयस्य अभावं सूचयति। त्रिशूलं तावत् रक्षायाः प्रतीकं भवति। पुनश्च कालत्रयं, भूतकालः, वर्तमानकालः, भविष्यत्कालः तथा अवस्थात्रयं, जागृतावस्था, स्वप्नावस्था, सुषुप्त्यवस्थायाश्च सूचकम्। ईश्वरस्मरणं ध्यानं च सर्वदा कर्तव्यम् इति स्मारयितुं रुद्राक्षमाला। डमरु तावत् आनन्दस्य सूचकम्। मनसि सर्वदा आनन्दभावः रक्षणीयः। व्याघ्रस्य त्वक् तावत् संसारः। यदि तावत् अस्माकं वशे न भवति संसारः, तर्हि वयं तेन एव हताः भवेम। अतः संसारः अस्माकं नियन्त्रणे भवेत् इति दर्शयितुं व्याघ्रस्य त्वक् इति शम्।